न्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां स्महे सार्वधातुक लोट्लकार अदन्ताङ्गानां परस्मैपदी धातूनां सिद्धप्रत्ययाः प्रथमपुरुषः तु तात् षः उत्तमपुरुषः विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् लोच भूसत्तायाम् प्रथमपुरुषः भवतु भवतात् भवतां भवन्तु मध्यमपुरुषः भव भवतात् भवतम् भवता, उत्तमपुरुषः भवानि भवाव भवाम दिवु क्रीडायाम् दीव्यतु दीव्यतात् दीव्यताम्

तुदाव चुरस्तेये चोरयतु चोरयतात् चोरयतां चोरयन्तु चोरय चोरयतात् चोरयतम् चोरयत चोरयानि चोरयाव चोरयाम ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां उपास्महे।